सर्वे बालवर्तमानं नमस्ते। मम नाम डॉक्टर चिंतकुंड शिवारेड्डी। अत्र रायलसीमा प्रांते कड़पस्य हमारा बैनर में त्रीणि सम्यक् विषयानि सन्ति। एक वयं परिशीलना कर्तुं चेत् तत्र एक वटवृक्षम् अस्ति। वृक्षाः नाम परोपकारार्थं फलानि दत्तम् इति संस्कृतम् एक वाक्यम् एक श्लोकं में एक पादम् अस्ति। परोपकारार्थं फलन्ति वृक्षाः इति। वृक्षं नाम परोपकारार्थं फलन्ति। प्रति हिन्दुः अपि परोपकारार्थमेव कार्यं करोति इति मम भावः। प्रति हिन्दुः अपि परोपकारार्थमेव कार्यं करोति इति मम भावः। तत्र धर्मो रक्षित रक्षितः इति हमारे लोगे में एक शीर्षिका अस्ति। धर्मः इति धरति इति धर्मः, धरति धारयति इति धर्मः। संस्कृत में दो उत्पत्ति अर्थाः सन्ति। नाम व्यासभगवानः एक विषयः उक्तं धर्मः इति निर्वचनं। सः चतुर्वेदानि दत्तम्, अष्टादश पुराणानि दत्तं, ब्रह्मसूत्राणि दत्तं, पंचमवेदं नाम महाभारतं दत्तं, महाभारते भगवद्गीता दत्तं, भगवद्गीते विष्णुसहस्रनाम दत्तं। एतानि सर्वाणि तत्र वेदवाङ्मयं दत्तं। अत्र संस्कृतवायं बहूनि दत्तं। व्यास नाम विस्तारयति इति व्यासः इति संस्कृते उत्पत्त्यर्थमिति। बहवः वेदवाङ्मयं दत्तं, संस्कृतवाङ्मयमपि दत्तं। एकः शिष्यः उक्तं, महा गुरुवर्य इतनी विद्या इतनी संपदा दत्तं, इतनी विज्ञानं दत्तं भवतः। एतत् विज्ञानं सर्वं एकं वाक्यं में निर्वचनं दिया इति उक्तम् एकः शिष्यः। इतना మొత్తమైనటువంటి విజ్ఞానానికి ఏ వాక్యంలో నిర్వచనం ఇవ్వమని చెప్పేసి అడిగారు. వ్యాస భగవానः ఉక్తం పరోపకారాయ పుణ్యాయ పాపాయ పరపీడనం ఇది ఏవ మమ మొత్తం వాంగ్మయం ఇది ఏవ అని చెప్పేసి వ్యాస భగవాన్ దత్తం. ప్రతి హిందూ अपि तदेव मार्गेण वयमपि गच्छेत्। हमारा धर्मः अपि प्रति हिंदू अपि धर्मः मूलः इति मम अभिप्रायः। सर्वेभ्यः